ॐ प्रणम्यं शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यम् आयुर्कामार्थसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथाष्टमं नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपति द्वादशं तु गजाननं द्वादशतानि नामानि त्रिसन्ध्या या पठेत् नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो विद्यार्थी लभते विद्या धनार्थी लभते धनं पुत्रार्थी लभते पुत्रा मोक्षार्थी लभते गतिं जपेन्द्र गणपति स्तोत्रं षडर्मासे फलं लभेत् संवत्सरेण सिद्धि च लभते नात्र संशया अष्टाभ्यो ब्राह्मणैश्च लिखिता या समर्पये तस्य विद्या भवेत् सर्वा गणेशाय प्रसादता ॐ प्रणम्यं शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यम् आयुर्कामार्थसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथाष्टमं नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपति द्वादशं तु गजाननं द्वादशतानि नामानि त्रिसन्ध्या या पठेत् नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो विद्यार्थी लभते विद्या धनार्थी लभते धनं पुत्रार्थी लभते पुत्रा मोक्षार्थी लभते गतिं जपेन्द्र गणपति स्तोत्रं षडर्मासे फलं लभेत् सर्वसंवत्सरेण सिद्धि च लभते नात्र संशया अष्टाभ्यो ब्राह्मणैश्च लिखिताय या समर्पये तस्य विद्या भवेत् सर्वा गणेशाय प्रसादता ॐ प्रणम्यं शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यम् आयुर्कामार्थसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथाष्टमं नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपति द्वादशं तु गजाननं द्वादशतानि नामानि त्रिसन्ध्या या पठेत् नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो विद्यार्थी लभते विद्या धनार्थी लभते धनं पुत्रार्थी लभते पुत्रा मोक्षार्थी लभते गतिं
जपेन्द्र गणपति स्तोत्रं षडिर्मासे फलं लभेत् संवत्सरेण सिद्धि च लभते नात्र संशयः अष्टभ्यो ब्राह्मणैश्च लिखित्वा या समर्पये तस्य विद्या भवेत् सर्वा गणेशाय प्रसादतः। प्रणम्यं शिरसा देवं गौरीपुत्रं विनायकं भक्तावासमस्मे नित्यम् आयुर्कामार्थसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथाष्टमं नवमं बालचन्द्रं च दशमं तु विनायकम् एकादशं गणपति द्वादशं तु गजाननं द्वादशतानि नामानि त्रिसन्ध्या पठेत् नरः न च विघ्नभयन्तस्य सर्वसिद्धिकरं प्रभो विद्यार्थी लभते विद्या धनार्थी लभते धनं पुत्रार्थी लभते पुत्रा मोक्षार्थी लभते गतिम् जपेन्द्र गणपति स्तोत्रं षडिर्मासे फलं लभेत् संवत्सरेण सिद्धि च लभते नात्र संशयः अष्टभ्यो ब्राह्मणैश्च लिखिता या समर्पये तस्य विद्या सर्वे भवेत् सर्वा गणेशाय प्रसादतः। ॐ